पदये नमः नमः सर्वनाजनिव्याधिना व्याधिना पदये नमो नमः कृपारिणि शङ्किने सेनानां पदये नमो नमः शङ्किने श्रीपते तत्करानां पदये नमो नमो वञ्चदे वरगञ्चदे स्ताजूनां पदये नमो नमः चेरवे वरजराजारण्यानां पदये नमो नमः स्वगामिभ्यो विरागोभ्यो मुष्टदां पदये नमो नमः मभ्यो नक्कन्दरग्रन्थानां पदये नमो नमः उष्णेशिने गजराजगुरुञ्जानां पदये नमो नमः शुभभ्यो गणनाभ्यः नमो नमः आदनवानेभ्यः प्रददानेभ्यः नमो नमः आयच्छभ्यः सिद्धभ्यः नमो नमः श्रीभ्यो विद्येभ्यः नमो नमः आसीनेभ्यः सुजानेभ्यः नमो नमः स्वभ्यो जाग्रभ्यः नमो नमः तीर्थभ्यो दामभ्यः नमो नमः सभाभ्यः सभापतिभ्यः नमो नमः अश्वेभ्यः अश्वपतिभ्यः नमो नमः महाव्याधिनेभ्यः विद्यन्तेभ्यः नमो नमः गणाभ्यः नमो नमः सेभ्यः सपतिभ्यः नमो नमः व्रतेभ्यः व्रतपतिभ्यः नमो नमः गणेभ्यः गणपतिभ्यः नमो नमः विलोमेभ्यः विश्वलोमेभ्यः नमो नमः महाभ्यः चिल्लनेभ्यः नमो नमः रथेभ्यः रथेभ्यः नमो नमः रथेभ्यः रथेभ्यः नमो नमः सेनाभ्यः सेनाभ्यः नमो नमः क्षत्रुभ्यः संग्रहेभ्यः नमो नमः सक्षभ्यः नगारेभ्यः नमो नमः कुलालेभ्यः कर्मालेभ्यः नमो नमः पुञ्जिष्टेभ्यः विशालेभ्यः नमो नमः ईश्वरभ्यः नगरभ्यः नमो नमः प्रणयभ्यः स्मरेभ्यः नमो नमः अश्वभ्यः सवारेभ्यः नमो नमः